इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। निर्वाचनायोगेन तेलंगाना प्रशासनात् रायथू बंधु योजनान्तर्गतं वित्तीय सहायता वितरणस्य अनुमतिः प्रत्यावर्तिता। तेलंगानायां प्रमुख राजनीतिक दलानां मुख्यनेतारः अधिकाधिक मतदातॄन् आक्रष्टुं सर्वसम्भवान् प्रयासान् कुर्वन्ति, यतोहि विधानसभा निर्वाचनाय प्रचाराभियानस्य श्वः समापनं भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः आशां प्रकटितवती यत् प्रथमं मानवयुक्तं समुद्रयानाभियानं देशाय सफलताम् आनेष्यति। इस्राएल हमासयोः मध्ये युद्धविरामस्य अद्य अन्तिमः चतुर्थः च दिवसो जातः। भारतीय ऋतुविज्ञान विभागेन पूर्वानुमानितं यत् जम्मूकश्मीर, उत्तराखण्ड, हिमाचल प्रदेशानां केषुचित् भागेषु वृष्टिः, हिमपातः, विद्युत्पतनं, तुषारवृष्टिः इत्येतेषां सम्भावना वर्तते। अपि च अशेषे हि देशे विश्वे च गुरुनानक देव जयन्ती आमान्यते। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च शुभावसरेऽस्मिन् जनेभ्यः शुभकामनाः प्रदत्तवन्तः। अथ वार्ताः विशदीकृत्य। निर्वाचनायोगेन तेलंगाना प्रशासनात् रायथू बंधु योजनान्तर्गतं वित्तीय सहायता वितरणस्य अनुमतिः प्रत्यावर्तिता, यतोहि एकः मन्त्री एकस्यां जनसभायाम् अस्मिन् योजनाविषये वदन् आदर्शाचारसंहितायाः उल्लङ्घनं कृतवान्। निर्वाचनायोगेन उक्तं यत् तेलंगाना राज्ये आदर्शाचारसंहितायाः प्रचलने सति अस्याः योजनायाः वित्तीय सहायतायाः वितरणं नैव भविष्यति। आयोगेन स्वीयान्वेषणे ज्ञातं यत् निर्वाचने भारत राष्ट्रसमितेः प्रत्याशी अथ च तेलंगानायाः वर्तमान वित्तमन्त्री टी हरीश रावः रायथू बंधु योजनायाः वितरण दिनाङ्कात् प्रागेव स्ववक्तव्यं प्रदाय न केवलं आदर्शाचार संहितायाः प्रावधानानाम् उल्लङ्घनं कृतवान्, अपितु असौ योजनान्तर्गतं वितरणस्य प्रचारं कृत्वा निर्धारित नियमानामपि उल्लङ्घनं कृतवान्। तेलंगानायां प्रमुख राजनीतिक दलानां मुख्यनेतारः अधिकाधिक मतदातॄन् आक्रष्टुं सर्वसम्भवान् प्रयासान् अथ च विभिन्न क्षेत्राणां यात्राम् अपि कुर्वन्ति, यतोहि विधानसभा निर्वाचनाय प्रचाराभियानं श्वः समाप्तो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी करीमनगर महबूबाबाद जनपदयोः नैर्वाचनिक जनसभां सम्बोधितवान्। राष्ट्रपतिः द्रौपदी मुर्मुः आशां प्रकटितवती यत् प्रथमं मानवयुक्तं समुद्रयानाभियानं देशाय सफलताम् आनेष्यति। तया कथितं यत् इदं समुद्रयानम् अभियानं गहनसमुद्रस्य संसाधनानां जैव विविधतायाश्च अध्ययनं करिष्यति, यत् देशाय चन्द्रयान तृतीयं सादृशं भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः स्वकीयस्य गृहराज्यस्य ओडिशायाः पारादीपे पारादीप पोर्ट ट्रस्ट इत्यनेन आयोजिते बोयिताबन्दन उत्सवे उत वा नौकानां पूजोत्सवे भागं भजितवती। प्रधानमन्त्री नरेन्द्र मोदी विश्व जलवायु परिवर्तन शिखर सम्मेलने भागग्रहणाय गुरुवासरात् दुबई इत्येतस्य संयुक्त अरब अमीरातस्य द्विदिवसीय यात्रायां भविष्यति। शिखर सम्मेलनमिदं देशानां 28तमस्य सम्मेलनस्य उच्चस्तरीयं प्रखण्डम् अस्ति। COP28 इति सम्मेलनं जलवायु परिवर्तने संयुक्त राष्ट्र रूपरेखा सम्मेलनाय अस्ति, यत् श्वः आरभ्य दिसम्बर मासस्य 12 दिनाङ्कं यावत् प्रचलिष्यति। देशानां सम्मेलनमिदं ऋतुदशा परिवर्तने आगताभ्यः समस्याभ्यः निवारणाय सामूहिक कार्याचरणं प्रति अद्भुत अवसरं प्रददाति। अवधेयं वर्तते यत् ग्लासगो इत्यत्र COP28 इत्यस्मिन् सम्मेलने प्रधानमन्त्रिणा भारतस्य महत्वपूर्ण योगदानस्य रूपेण पञ्चामृत नामकस्य 5 विशिष्टलक्ष्यस्य घोषणा विहिता आसीत्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदं
इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। इस्राएल हमासयोः मध्ये युद्धविरामस्य अद्य अन्तिमः चतुर्थः च दिवसो वर्तते। युद्धविरामस्य प्रारम्भिकेषु दिवसेषु हमास इत्यनेन फिलिस्तीन देशीय 7,100 बन्धकानां परावर्तने आहत्य 58 बन्धकाः विमोचिताः। हमास संघटनम् इस्राएल देशेन सह प्रचलिते युद्धविरामे वर्तमान 4 दिवसानां सहमतिम् अग्रे वर्धनाय याचनां करोति। अथ च इस्राएल देशस्य प्रधानमन्त्री अपि उक्तवान् यत् मूलसहमतिम् अग्रे वर्धयितुं शक्यते। वर्तमान युद्धविरामावधेः अद्य अन्तिमे दिवसे इतोपि इस्राएल फलिस्तीन देशयोः बन्धकाः विमुक्ताः भविष्यन्ति। भारतीय ऋतुविज्ञान विभागेन पूर्वानुमानितं यत् जम्मू कश्मीर, उत्तराखण्ड, हिमाचल प्रदेशानां केषुचित् भागेषु वृष्टिः, हिमपातः, विद्युत्पतनं, तुषारवृष्टिः इत्येतेषां सम्भावना वर्तते, यतोहि सम्भाव्यते यत् सक्रिय पश्चिमीय विक्षोभः पूर्वदिशां प्रति अग्रे वर्धिष्यति। आकाशवाण्याः सह वार्तां कुर्वन् ऋतुविज्ञान महानिदेशकः डॉक्टर मृत्युंजन महापात्रः उक्तवान् यत् उत्तरप्रदेश मध्यप्रदेशयोः केषाञ्चित् भागानां सहैव महाराष्ट्रस्य विदर्भ क्षेत्रे अपि वृष्टिः, तुषारवृष्टिः, विद्युत्पतनम् इत्येतेषां सम्भावना वर्तते। गुजराते अधिकभागेषु तीव्रवायुना विद्युत्पतनेन च सह अतिवृष्टिः सञ्जाता। सुरेन्द्रनगर जनपदस्य चूडा इत्येतस्मिन् स्थले सर्वाधिका वृष्टिः जाता। राज्ये विद्युत्पतनकारणात् 16 जनाः दिवङ्गताः। अकालोत्पन्नात् वृष्टिकारणात् सस्यानां महतिः हानिः अभवत्। 42तमं भारतान्ताराष्ट्रिय व्यापारमेलकम् अद्य नवदिल्ल्याः प्रगति मैदान इत्याख्ये सम्पन्नं भविष्यति। मेलकमिदम् अस्मिन् मासे 14 दिनाङ्के आरब्धं जातम्। मेलके देशविदेशाभ्यां 3,000 प्रदर्शकाः विभिन्नप्रकारकाणाम् उत्पादकानां वितरणं कुर्वन् भागं गृहीतवन्तः। अस्मिन् वर्षे बिहार, केरल राज्ये सहभागी राज्यरूपेण स्तः। तत्रैव दिल्ली, जम्मू कश्मीर, झारखण्ड, महाराष्ट्र, उत्तरप्रदेश राज्यानि प्रमुखराज्यरूपेण वर्तन्ते। मेलके दिव्यांग वरिष्ठ नागरिकेभ्यः निःशुल्क प्रवेशो वर्तते। केरल राज्ये विकसित भारत संकल्प यात्रा अद्य तिरुवनन्तपुरम, कोल्लम, पथानामथिट्टा, कन्नूर, मल्लपुरम, कासरगोड जनपदेषु आरब्धा। श्वः यात्रायं कोझिकोड, त्रिशूर, वायनाड जनपदेष्वपि आरप्स्यते। यात्रायाः उद्देश्यं केन्द्रप्रशासनस्य प्रमुखयोजनानां विषये नागरिकेभ्यः जागरूकतोत्पादनं वर्तते। अनेन प्रधानमन्त्रिणः प्रमुखयोजनानां सकारात्मकप्रभावानां प्रदर्शनं भवति। यात्रायाः माध्यमेन प्रधानमन्त्री जनधन योजना, आयुष्मान भारत, कृषक सम्मान निधि योजना, प्रधानमंत्री प्रमाण योजना, उज्ज्वला योजना, जनौषधिः, खेलो इंडिया इत्येतेषां योजनानां लाभार्थिनः स्वानुभवं कथयन्ति। आयरिश लेखकः पॉल लिंचः स्वीयोपन्यासाय प्रोफेट सॉन्ग इत्यस्मै अस्य वर्षस्य बुकर पुरस्कारं विजितवान्। ह्यः लण्डनस्थिते एकस्मिन् कार्यक्रमे भारतीयमूलस्य लेखिकायाः चेतनामारोः प्रथमोन्यासं वेस्टर्न लैंड इत्यमुं पराजित्य पॉल लिंचः पुरस्कारम् अयं विजितवान्। 46 वर्षीयः लिंचः स्वीय उपन्यासपुस्तके आयरलैण्डस्य अन्यायपूरितं दृष्टिं लिखितवान्। इति वार्ताः।